కనక మహాలక్ష్మి మా కన్న తల్లి కరుణించి కాపాడే కల్పవల్లి కల్పవల్లి కనక మహాలక్ష్మి మా కన్న తల్లి కరుణించి కాపాడే కల్పవల్లి కల్పవల్లి. వీక్షణలే మాకు వసగు జయములు నీ చల్లని దరహాసమే మాకు వేయి వరములు. నీ కటాక్ష వీక్షణలే మాకు వసగు జయములు నీ చల్లని దరహాసమే మాకు వేయి వరములు. నీ గుడి ముంగిట నిలిచి పిలిచేము ఆర్తితో నీ గుడి ముంగిట నిలిచి పిలిచేము ఆర్తితో నీ రూపమే మదిని నిలిపి కొలిచేము భక్తితో. కనక మహాలక్ష్మి మా కన్న తల్లి కరుణించి కాపాడే కల్పవల్లి కల్పవల్లి. అన్నపూర్ణ ఆదిశక్తి మహాలక్ష్మి వీవే అందరి మొరలాలించే జగదంబవు నీవే. అన్నపూర్ణ ఆదిశక్తి మహాలక్ష్మి వీవే అందరి మొరలాలించే జగదంబవు నీవే. ఆదియు అంతము మధ్యము అంతయు నీవమ్మ ఆదియు అంతము మధ్యము అంతయు నీవమ్మ అనుదినము మముగాచే భారము నీదమ్మ. కనక మహాలక్ష్మి మా दीपेन साध्यते सर्वं पूजा दीपं नमोस्तुते गोदीपदीपदीपस्थं पूजा दीपं सनातनः तावत्कलम्प्रीतिकाले राज्वलन्तं सुस्थिरा दीपलक्ष्मीदेवतायै नमो नमः. ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा. नागसाशीवेकने औषधाचरण अरुन्धती वशिष्ठाभ्यो नमः श्री सीतारामाभ्यो नमः सर्वेभ्यो महाजनेभ्यो नमः. अयं मुहूर्तः शुभमुहूर्तोऽस्तु. नागबालाजी अमृत कुमार नाम श्री दुर्गा जशवंत नाम धैर्य विजय अभय आयु आरोग्य ऐश्वर्य अभि
एव अंतिमनास्पदाः उक्षोदसाग्रासर्वे सप्तद्वीपावसुन्धरा अर्पितोजर्वेदसामवेदाशधर्मणः अंगीसाजर्वसांसमाश्रिताः आग्रसे एषधाविति पवित्रे वरित्रे उत्थेरे केशवर्धने आपवा इदं सर्वमिष्टा भूतान्याप प्राणाव आप पजवाप नमाप भूप्राप सुन्दाराप विराडाप स्वराडाप चन्द्रापस्याप ज्योतिविश्याप यजोदशास्मान् सर्वादेवता आप भूर्भवस्वराप भून् चाचकोदने भागीरथी विख्याता पंचगंगा प्रकीर्तिताः अनिर्दिष्टि पापने जले विशेषित चलकोंडि देवता पूजा तंत्रदक्षय करका प्रसोदकेना पूजा द्रव्यान् संप्रोक्ष्य देवम् आत्मानत संप्रोक्ष्य चिरपूजितलकोण्डम विघ्नेश्वर मातां राजेन्द्रवपे इंद्रवन्ता नमो गणपते ब्रह्मणां ब्रह्मणस्पते महागणाधिपतये नमः ध्यायामि श्री महागणाधिपतये नमः आवाहयामि नक्षत्रवेणि राजाय नमः ओम विनायकाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम फालसुंदराय नमः ओम गजाननाय नमः ओम वक्रतुंडाय नमः ओम शोत्पकर्णाय नमः ओम हेरंबाय नमः ओम स्कंदपूर्वजाय नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम कुमारगुरवे नमः श्री लक्ष्मी गणपति स्वामी देवताये नमो नमः श्री महागणाधिपतये नमो नमः षोडश नाम अभिपूजा समर्पयामि नमस्कारं परिमल धूपमाग्रापयामि दीपं प्रज्वलिंचंడి साक्षात् देवं दर्शयामि भवदेवान्तरा शुद्ध आस्वदं समर्पयामि निवेदयामि ओम प्राणात्मे नमः ओम वाणात्मे नमः ओम ज्ञानात्मे नमः ओम दानात्मे नमः ओम समानात्मे नमः मध्ये मध्ये अमृतपाल समर्पयामि मल्लापुरसाद निर्जलंడి आनंदमंगल दिव्य नीराजनं दर्शयामि नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि नमस्कारोमि नमस्कारं समर्पयामि जीवन्त श्री गणेश महाराज की श्री महागणपति देवता समेत सुनावधारंतो उसके पुत्र परिवार समेत सूर्यग्रहमावाहयामि स्थापयामि पूजयामि आद्याजस्मशमेत देवस्पदस्वामविष्टिं भवावादिस्य संगणे चतुर्ग्रहं सांगं सायुधं समाहनं शक्ति पत्नी पुत्र परिवार समेत चंद्रग्रहमावाहयामि स्थापयामि पूजयामि अग्निर्मोर्धादिवः प्रदुपदिच्छुत्यायम् अभागो नेतागं सजिम्पने अंगारग्रहं सांगं सायुधं समाहनं शक्ति पत्नी पुत्र परिवार समेत अंगारग्रहमावाहयामि स्थापयामि पूजयामि और परिवार समेत बुधग्रहमावाहयामि स्थापयामि पूजयामि बृहस्पति अधियर्यो अर्हा पत्नी पुत्र परिवार समेत बृहस्पतिग्रहमावाहयामि स्थापयामि पूजयामि ओम शुक्रंते अन्यद्वेदन्ते अन्यद्वेदोपेहनि शुक्रग्रहमावाहयामि स्थापयामि पूजयामि ओम समश्रग्रहमावाहयामि स्थापयामि पूजयामि ओम कयानश्चित्र आगमज्योति सदामृतसखा कयानश्चिष्ठयामृतः राहुग्रहं सार्गं सायुधं समाहनं शक्ति पत्नी पुत्र परिवार समेत राहुग्रहमावाहयामि स्थापयामि पूजयामि केतुं ब्रह्मण्य केतुमेवेशवर्यावेशजे संसिद्धिर्जागिताः केतुवनं साङ्गं ब्रह्मावाहयामि स्थापयामि पूजयामि अस्तो प्रजानि हर्वान् स्वावेशानि विभो भवानः यत्वेम हे प्रतिदन्नो दिशस्ता शन्नः येदिप्रदेशस्ते वास्तवशमावाहयामि स्थापयामि पूजयामि वास्तो अष्टदे शक्मया सुगोसदाते सक्षेम हिरण्मया घातमत्या आवाहयामि क्षेत्रसिद्धामिको हितेने विजयामसि रामसंभुजित्तवासनाविदातीत्यसे क्षेत्रमार्गमावाहयामि स्थापयामि पूजयामि यतयेन्द्र भवामः स्वस्तिदाविशस्पतिर्वत्रः विरुद्धो संसृष्टं वयं सनातनवृक्षस्यानन्त कामधेनवः चिन्तामृतस्ता देवतामुदीरयेत् अच्युतानन्द गोविन्दाय नमः अच्युतानन्द गोविन्दमावाहयामि स्थापयामि पूजयामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योन्मुक्षीयमामृतात् त्र्यम्बकाय नमः रुचिरेमावाहयामि स्थापयामि पूजयामि केशव नारायण माधव गोविन्द विष्णु मधुसूदन त्रिक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर श्रीकृष्ण वासुदेव दामोदराय नमः दामोदराय हनुमत सीता लक्ष्मण परिवार देवता पूर्वक रामचंद्र स्वामी देवता मावाहयामि स्थापयामि पूजयामि ओम तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् देवसेना वल्ली समेत सुब्रह्मण्येश्वर स्वामी देवता आवाहयामि स्थापयामि पूजयामि ब्रह्मदेवानां मृतवेक्तवेनां रुद्राणां महेश्वरमृगाणां श्रीणां रुद्राणां दुष्पति धर्मणानागं स्वामः पवित्रमध्ये त्रिभिन्नो प्रणव देवी मध्ये त्रिभिन्नो ब्रह्माण्डमावाहयामि स्थापयामि पूजयामि ओम प्रणव देवी सरस्वती वाजे विराजनेवते धेनाम वित्रे तत्पत्नी महासरस्वती मावाहयामि स्थापयामि पूजयामि इदं विष्णुर्विचक्रमे त्रेधानितदेवतं समूढमस्य बाहुश्रे महाविष्णुमावाहयामि स्थापयामि पूजयामि पद्मासने पद्मकरे सर्वलोकैकपूजिते नारायण प्रिये देवी सुप्रीता भव सर्वदा श्री महालक्ष्मी मावाहयामि स्थापयामि पूजयामि ओम कद्रुद्रमावाहयामि
स्थापयामि पूजयामि यमाय स्वामिको श्रुतेयमानि जुहुता हविः यमकुम्भयज्ञानच्छत्यज्ञदालं कृतः कालनावाहयामि स्थापयामि पूजयामि ब्रह्मे वर्चश्रुते हवमध्याजुनया रामवस्य राजके वरुणिकालनावाहयामि स्थापयामि पूजयामि तववायो भ्रष्टाचारान् धृता मामासुकोसो महारणीयकरणीयददातु आरतीवं प्रदर्शनयोदाक्षस्मै कुबेराय नमः कुबेरदिक्पालकमावाहयामि स्थापयामि पूजयामि तमीशा आनन्दजगदस्तुतिर्निर्वाणसुजोषाः यस्यं सदेस्तवदेदाये भद्रेन्द्र ज्येष्ठा अस्ताम् अवन्तदेवाः ओध्यावशमावाहयामि स्थापयामि पूजयामि शिवनापृथ्वीभवानक्षराणि देशिनि इच्छारसर्वसुत्रदाः पृथ्वीमावाहयामि स्थापयामि पूजयामि सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते अस्मिन् ग्रामदेवतायाम् आवाहयामि स्थापयामि पूजयामि ओम नमो यदाविदः वेदः सनः परुषतति दुर्गाणि विश्वानामे विशुद्धिन्द्रदात्यग्निः इष्टदेवता दुर्गामावाहयामि स्थापयामि पूजयामि विश्वारिणा दुर्गः जातवेदस्यं धन्यनारायणुजातवेशे अग्नयात्रमनसागुणमः ध्यायामि ध्यानं समर्पयामि मल्लारि लक्ष्मीद्रवेण्डि हिरण्यवर्णां हरणींसवन्नतस्रजा चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आवाहयामि आवाहयामि मल्लारि पुगुलु पेट्टंడి नवरत्न खचित हेमसिंहासनं समर्पयामि लक्ष्मीद्रवेण्डि मनपस्थित आवाहय सर्वाभ्यो देवताभ्यो नमो नमः नवरत्न खचित हेमसिंहासनं समर्पयामि आदयोः पार्थ्यं समर्पयामि कांसो अस्थिरां हिरण्यप्ताकारं आद्राञ्जलं देवदृतां दर्शयन्तीं तत्रेस्थितां मृत्युवन्नान्तामिह वः पये श्रियः मल्लारि नमः मनपस्थित आवाहय सर्वाभ्यो देवताभ्यो नमो नमः हस्तयोः अर्घ्यं समर्पयामि चन्द्राम्रभासां यस्य आचरणं तेन श्रियं लोके देवतिष्ठामदारां तामत्तनेमि शरणमहं प्रपद्ये लक्ष्मीर्मेण स्थितां त्वामृणे मल्लारि मुखे शुद्ध आचमनीयं समर्पयामि आपहिष्टामय भवस्थानपूर्त्यधिधातना अनिकाश्रितको गुरुकुलुचिन्तयन्ति आपहिष्टामय भवस्थानपूर्त्यधिधात्रा महरणाचक्षणे यावश्यकतमवर्षः तस्य वादे देहनः वृषदेवमात्रः तस्मा अरङ्गमानो यस्य क्षया जन्मथा आपोजनयथाचनः आदित्यवर्णेतपसोदजातो वनस्पतिस्तव वृक्षपतिबिम्बः तस्य फलानिदपशानदन्तो वायान्तरायास्य वाह्या लक्ष्मीः मनवस्थित आवाहित सर्वाभ्यो देवताभ्यो नमो नमः स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रं कृत्वन्ति उपयुज्यमानं देवस्य कीर्तिस्य वर्णासः रात्रभूतास्ति राष्ट्रेष्वेन कीर्तिमूर्तिं ददातु मे मनवस्थित आवाहित सर्वाभ्यो देवताभ्यो नमो नमः वस्त्रैकं समर्पयामि రెండు పువ్వులు పెట్టండి विक्रमाय नमः रामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षयाय नमः नारसिंहाय नमः अच्युताय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णाय ब्रह्मणे नमो नमः प्रभृत्यै नमः विभृत्यै नमः विद्याय नमः सर्वभूतहितप्रदाय नमः श्रद्धाय नमः विभूत्यै नमः शुभे नमः धर्मात्मिकाय नमः काचे नमः पद्मालयाय नमः पद्माय नमः सुजय नमः स्वाहाय नमः सुधाय नमः सुधाय नमः धन्याय नमः हिरण्मये नमः लक्ष्मी नमः नित्यविष्णाय नमः विमः कमलाय नमः कान्ताय नमः कामाक्षी नमः तत्संभवाय नमः अनुग्रहाय नमः बुद्धये नमः अनगाय नमः हरिवल्लभाय नमः अशोकाय नमः अमृताय नमः दीप्ताय नमः लोकसौकर्यविनाशिन्ये नमः धर्मनिलयाय नमः करुणाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्महस्ताय नमः पद्माक्षी नमः पद्मसुन्दरी नमः पद्मोद्भवाय नमः पद्ममुखे नमः पद्मनाभप्रियाय नमः पद्ममालाधराय नमः वेद्ये नमः पद्मन्ये नमः गुणाय नमः चन्द्राय नमः चन्द्रगोहदर्ये नमः चतुर्भुजाय नमः इन्दिराय नमः इन्दुशीतलाय नमः आह्लादये नमः इष्ट्ये नमः दारिद्र्यनाशिन्ये नमः प्रीतिष्करण्ये नमः शान्ताय नमः शुक्रवार्यात्तराय नमः श्रीये नमः भास्कर्ये नमः बलिवरयाय नमः परारभाय नमः यशस्विन्ये नमः वसुन्धराय नमः दाराङ्गाय नमः हरण्ये नमः हिमालये नमः धनधान्ये नमः शुद्धये नमः श्रेयसौर्याय नमः नृपयसुन्दराय नमः शुभाय नमः हिरण्यप्राकाराय नमः समुद्रवलयाय नमः जयाय नमः मंगलादेव्ये नमः इष्टवक्षस्त्रस्थाय नमः विष्णुपत्ये नमः प्रसन्नाक्षे नमः नारायणसमाश्रिताय नमः दारिद्र्यवंशन्ये नमः देव्ये नमः सर्व उपद्रवारिण्ये नमः मूलको नमः कालिये नमः लक्ष्मी नमः रुद्राय नमः विष्णुवल्लभाय नमः आदित्ये नमः दित्ये नमः सर्वमंगलादेवाय नमः सूर्यग्रहाय नमः चंद्रग्रहाय नमः वसव्योसाय
అనేది ఇంతలా బ్రహ్మణంతరహతే ఏకమేజమానాదిత్యేజోగులాది యస్య ప్రేదో భూత్లాదిత్యాదాద్యమన్వహం శ్రేయః సంకటదస్యంచ శ్రీరామసుందర్యవేద సుందరామిదే అందరస్తేస్తు సన్మంగళాని భవంతో నిత్యస్తేస్తు నిత్య సన్మంగళాని భవంతో మండపస్థిత ఆవాహిత సర్వాభ్యో దేవతాభ్యో నమో నమః ఆనందమంగళ దివ్య నీరాజనం దర్శయామి అస్మిన్ జలని అలా అమ్మవారికి చూపిస్తూ ఫోటోలు చూడండి సరిపోదు అమ్మవారికి అలా చూపిస్తూ ఆయన చూడండి నీరాజనం దర్శయామి నీరాజనాంతరం పుష్పార్ఘ్యం సమర్పయామి నమస్కరోమి నమస్కారాన్ని సమర్పయామి జై బోలో మాతా మహారాజ్ఞి కి జై బోలో మాతా మహారాజ్ఞి కి జై బోలో మాతా మహారాజ్ఞి కి తల్లి కరుణించి కాపాడే కల్పవల్లి కల్పవల్లి కనక మహాలక్ష్మి మా కన్న తల్లి కరుణించి కాపాడే కల్పవల్లి కల్పవల్లి అలాగే కూర్చుని స్వాగతం